अथातो दिनचर्याध्यायं व्याख्यास्यामः। अथातो दिनचर्याध्यायं व्याख्यास्यामः। इति ह स्माहुरात्रेयादयो महर्षयः। इति ह स्माहुरात्रेयादयो महर्षयः। ब्राह्मे मुहूर्त उत्तिष्ठेत्। ब्राह्मे मुहूर्त उत्तिष्ठेत्। स्वस्थो रक्षार्थमायुषः। स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य। शरीरचिन्तां निर्वर्त्य। कृतशौचविधिस्ततः। कृतशौचविधिस्ततः। ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः। ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः। ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः। अर्कन्यग्रोधखदिर। अर्कन्यग्रोधखदिर। करञ्जककुभातिजम्। करञ्जककुभादिजम्। अर्कन्यग्रोधखदिर करञ्जककुभातिजम्। अर्कन्यग्रोधखदिर करञ्जककुभादिजम्। प्रातर्भुक्त्वा च मृद्वग्रम्। प्रातर्भुक्त्वा च मृद्वग्रम्। कषायकटुतिक्तकम्। कषायकटुतिक्तकम्। प्रातर्भुक्त्वा च मृद्वग्रम् कषायकटुतिक्तकम्। प्रातर्भुक्त्वा च मृद्वग्रम् कषायकटुतिक्तकम्। अर्कन्यग्रोधखदिर करञ्जककुभादिजम्। प्रातर्भुक्त्वा च मृद्वग्रम् कषायकटुतिक्तकम्। अर्कन्यग्रोधखदिर करञ्जककुभादिजम्। प्रातर्भुक्त्वा च मृद्वग्रम् कषायकटुतिक्तकम्। कनीन्यग्रसमस्थौल्यम्। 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 प्रगुणं द्वादशाङ्गुलम्। प्रगुणं द्वादशाङ्गुलम्। कनीन्यग्रसमस्थौल्यम् प्रगुणं द्वादशाङ्गुलम्। कनीन्यग्रसमस्थौल्यम् प्रगुणं द्वादशाङ्गुलम्। भक्षयेदन्तपवनम्। भक्षयेद्दन्तपवनम्। दन्तमांसान्यबाधयन्। दन्तमांसान्यबाधयन्। भक्षयेदन्तपवनं दन्तमांसान्यबाधयन्। भक्षयेद्दन्तपवनम् दन्तमांसान्यबाधयन्। कनीन्यग्रसमस्थौल्यं प्रगुणं द्वादशाङ्गुलं। भक्षयेदन्तपवनं दन्तमांसान्यबाधयन्। कनीन्यग्रसमस्थौल्यम् प्रगुणं द्वादशाङ्गुलम्। भक्षयेद्दन्तपवनम् दन्तमांसान्यबाधयन्। नाद्यादजीर्णवमथु। नाद्यादजीर्णवमथु। श्वासकासज्वरार्दिति। श्वासकासज्वरार्दिति। नाद्यादजीर्णवमथु। नाद्य श्वासकासज्व नाद्यादजीर्णवमथु श्वासकासज्वरार्दिति। नाद्यादजीर्णवमथु श्वासकासज्वरार्दिति। तृष्णास्य पाकहृन्नेत्र। तृष्णास तृष्णास्य पाकहृन्नेत्र। शिरः कर्णामयी च तत्। शिरः कर्णामयी च तत्। तृष्णास्य पाकहृन्नेत्र शिरः कर्णामयी च तत्। तृष्णास्य पाकहृन्नेत्र शिरः कर्णामयी च तत्। नाद्यादजीर्णममथु श्वासकासज्वरार्दिति। तृष्णास्य पाकहृन्नेत्र शिरः कर्णामयी च तत्। नाद्यादजीर्णवमथु श्वासकासज्वरार्दिति। तृष्णास्य पाकहृन्नेत्र शिरः कर्णामयी च तत्। सौवीरमञ्जनं नित्यं सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्। हितमक्ष्णोस्ततो भजेत्। सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्। सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्। चक्षुस्तेजोमयं तस्य चक्षुस्तेजोमयं तस्य विशेषात् विशेषात् श्लेष्मतो भयम्। विशेषात् श्लेष्मतो भयम्। चक्षुस्तेजोमयं तस्य विशेषात् श्लेष्मतो भयम्। चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम्। सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्। चक्षुस्तेजोमयं तस्य विशेषात् श्लेष्मतो भयम्। सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्। चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम्। योजयेत् सप्तरात्रेऽस्मात् योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम्। श्रावणार्थं रसाञ्जनम्। योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम्। योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम्। ततो नावनगण्डूष ततो नावनगण्डूष धूमताम्बूलभाक् भवेत्। धूमताम्बूलभाग्भवेत्। ततो नावनगण्डूष धूमताम्बूलभाक् भवेत्। ततो नावनगण्डूष धूमताम्बूलभाग्भवेत्। योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम्। ततो नावनगण्डूष धूमताम्बूलभाक् भवेत्। योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम्। ततो नावनगण्डूष धूमताम्बूलभाग्भवेत्। ताम्बूलं क्षतपित्तास्र ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषाम्। रूक्षोत्कुपितचक्षुषाम्। ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषाम्। ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषाम्। विषमूर्च्छामदार्तानाम् विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि। अपथ्यं शोषिणामपि। विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि। विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि। ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपि च चक्षुषाम्। विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि। ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषाम्। विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि। अभ्यङ्गमाचरेन्नित्यम् अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। सजराश्रमवातः। दृश् अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। दृष्टिप्रसादपुष्ट्यायुः दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदाढ्यकृत्। स्वप्नसुक्त्वक्त्वदाढ्यकृत्। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदाढ्यकृत्। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुक्त्वक्त्वदार्ढ्यकृत्। अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदाढ्यकृत्। अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः। दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुक्त्वक्त्वदार्ढ्यकृत्। शिरःश्रवणपादेषु। शिरःश्रवणपादेषु। तं विशेषेण शीलयेत्। तं विशेषेण शीलयेत्। शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। वर्ज्योऽभ्यङ्गः कफग्रस्त। वर्ज्योऽभ्यङ्गः कफग्रस्त। कृतसंशुद्ध्यजीर्णिभिः। कृतसंशुद्ध्य जीर्णिभिः। वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः। वर्ज्योऽभ्यङ्गः कफग्रस्त। वर्ज्योऽभ्यङ्गः कफ वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्य जीर्णिभिः। शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः। शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्य जीर्णिभिः। लाघवं कर्म सामर्थ्यम्। लाघवं कर्म सामर्थ्यम्। दीप्तोऽग्निर्मेधसः क्षयः। दीप्तोऽग्निर्मेधसः क्षयः। लाघवं कर्म सामर्थ्यम्। दीप्तोऽग्निर्मेधसः क्षयः। लाघवं कर्म सामर्थ्यम्। दीप्तोऽग्निर्मेधसः क्षयः। विभक्तघनगात्रत्वम्। विभक्तघनगात्रत्वम्। व्यायामादुपजायते। व्यायामादुपजायते। विभक्तघनगात्रत्वं व्यायामादुपजायते। विभक्तघनगात्रत्वं व्यायामादुपजायते। लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः। विभक्तघनगात्रत्वं व्यायामादुपजायते। लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः। विभक्तघनगात्रत्वं व्यायामादुपजायते। वातपित्तामयी बालः। वातपित्तामयी बालः। वृद्धो जीर्णी च तं त्यजेत्। वृद्धो जीर्णी च तं त्यजेत्। वातपित्तामयी बालः। वृद्धो जीर्णी च तं त्यजेत्। वातपित्तामयी बालः। वृद्धो जीर्णी च तं त्यजेत्। अर्धशक्त्या निषेव्यस्तु। अर्धशक्त्या निषेव्यस्तु। बलिभिः स्निग्धभोजिभिः। बलिभिः स्निग्धभोजिभिः। अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः। अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः। वातपित्तामयी बालः। वृद्धो जीर्णी च तं त्यजेत्। अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः। वातपित्तामयी बालः। वृद्धो जीर्णी च तं त्यजेत्। अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः। शीतकाले वसन्ते च। शीतकाले वसन्ते च। मन्दमेव ततोऽन्यदा। मन्दमेव ततोऽन्यदा। शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा। शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा। तं कृत्वानुसुखं देहं। तं कृत्वानुसुखं देहं। मर्दयेच्च समन्ततः। मर्दयेच्च समन्ततः। तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः। तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः। शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा। तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः। शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा। तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः। तृष्णाक्षयः प्रथमकः। तृष्णाक्षयः प्रथमकः। रक्तपित्तं शमः क्लमः। रक्तपित्तं शमः क्लमः। तृष्णाक्षयः प्रथमकः। रक्तपित्तं श्रमः क्लमः। तृष्णाक्षयः प्रथमकः। रक्तपित्तं शमः क्लमः। अतिव्यायामतः कासः। ज्वरश्छर्दिश्च जायते। अतिव्यायामतः कासः। ज्वरश्छर्दिश्च जायते। अतिव्यायामतः कासः। अतिव्यायामतः कासः। ज्वरश्छर्दिश्च जायते। ज्वरश्छर्दिश्च जायते। तृष्णाक्षयः प्रथमकः। रक्तपित्तं श्रमः क्लमः। अतिव्यायामतः कासः। ज्वरश्छर्दिश्च जायते। तृष्णाक्षयः प्रथमकः। रक्तपित्तं श्रमः क्लमः। अतिव्यायामतः कासः। ज्वरश्छर्दिश्च जायते। व्यायामजागराध्वस्त्री। व्यायामजागराध्वस्त्री। हास्यभाष्यादिसाहसम्। हास्यभाष्यादिसाहसम्। व्यायामजागराध्वस्त्री। हास्यभाष्यादिसाहसम्। व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसम्। गजं सिंह इवाकर्षन्। गजं सिंह इवाकर्षन्। भजन्नति विनश्यति। भजन्नति विनश्यति। गजं सिंह इवाकर्षन्। भजन्नति विनश्यति। गजं सिंह इवाकर्षन्। भजन्नति विनश्यति। व्यायामजागराध्वस्त्री। हास्यभाष्यादिसाहसम्। गजं सिंह इवाकर्षन्। भजन्नति विनश्यति। व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसम्। गजं सिंह इवाकर्षन्। भजन्नति विनश्यति। उद्वर्तनं कफहरं। उद्वर्तनं कफहरं। मेदसः प्रविलायनम्। मेदसः प्रविलायनम्। उद्वर्तनं कफहरं। मेदसः प्रविलायनम्। उद्वर्तनं कफहरं। मेदसः प्रविलायनम्। स्थिरीकरणमङ्गानां। स्थिरीकरणमङ्गानां। त्वक्प्रसादकरं परम्। त्वक्प्रसादकरं परम्। स्थिरीकरणमङ्गानां। त्वक्प्रसादकरं परम्। स्थिरीकरणमङ्गानां। त्वक्प्रसादकरं परम्। उद्वर्तनं कफहरं। मेदसः प्रविलायनं। स्थिरीकरणमङ्गानां। त्वक्प्रसादकरं परम्। उद्वर्तनं कफहरं। मेदसः प्रविलायनं। स्थिरीकरणमङ्गानां। त्वक्प्रसादकरं परम्। दीपनं वृष्यमायुष्यम्। दीपनं वृष्यमायुष्यं। स्नानमूर्जाबलप्रदम्। स्नानमूर्जाबलप्रदम्। दीपनं वृष्यमायुष्यं। स्नानमूर्जाबलप्रदम्। दीपनं वृष्यमायुष्यं। स्नानमूर्जाबलप्रदम्। कण्डूमलश्रमस्वेद। कण्डूमलश्रमस्वेद। तन्द्रातृड्दाहपाप्मजित्। तन्दातृड्दाह पाप्मजित्। कण्डूमलश्रमस्वेद। तन्द्रातृड्दाहपाप्मजित्। कण्डूमलश्रमस्वेद। तन्द्रातृड्दाह पाप्मजित्। दीपनं वृष्यमायुष्यं। स्नानमूर्जाबलप्रदम्। कण्डूमलश्रमस्वेद। तन्द्रातृड्दाहपाप्मजित्। दीपनं वृष्यमायुष्यं। स्नानमूर्जाबलप्रदम्। कण्डूमलश्रमस्वेद। तन्द्रातृड्दाह पाप्मजित्। उष्णाम्बुनादः कायस्य। उष्णामुनादः कायस्य। परिषेको बलावहः। परिषेको बलावहः। उष्णाम्बुनादः कायस्य। परिषेको बलावहः। उष्णामुनादः कायस्य। परिषेको बलावहः। तेनैव तूत्तमाङ्गस्य। तेनैव तूत्तमाङ्गस्य। बलहृत्केशचक्षुषाम्। बलहृत्केशचक्षुषाम्। तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम्। तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम्। उष्णाम्बुनाधः कायस्य परिषेको बलावहः। तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम्। उष्णाम्बुनाधः कायस्य परिषेको बलावहः। तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम्। स्नानमर्दितनेत्रास्य स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु। कर्णरोगातिसारिषु। स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु। स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु। आध्मानपीनसा जीर्ण आध्मानपीनसा जीर्ण भुक्तवत्सु च गर्हितम्। भुक्तवत्सु च गर्हितम्। आध्मानपीनसा जीर्ण भुक्तवत्सु च गर्हितम्। आध्मानपीनसा जीर्ण भुक्तवत्सु च गर्हितम्। स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु। आध्मानपीनसा जीर्ण भुक्तवत्सु च गर्हितम्। स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु। आध्मानपीनसा जीर्ण भुक्तवत्सु च गर्हितम्। जीर्णे हितं मितं चाद्यात्। जीर्णे हितं मितं चाद्यात्। न वेगानीरयेद्बलात्। न वेगानीरयेद्बलात्। जीर्णे हितं मितं चाद्यात्। न वेगानीरयेद्बलात्। जीर्णे हितं मितं चाद्यात्। न वेगानीरयेद्बलात्। न वेगितोऽन्यकार्यः स्यात्। न वेगितोऽन्यकार्यः स्यात्। नाजित्वा साध्यमामयम्। नाजित्वा साध्यमामयम्। न वेगितोऽन्यकार्यः स्यात्। नाजित्वा साध्यमामयम्। न वेगितोऽन्यकार्यः स्यात्। नाजित्वा साध्यमामयम्। जीर्णे हितं मितं चाद्यात्। न वेगानीरयेद्बलात्। न वेगितोऽन्यकार्यः स्यात्। नाजित्वा साध्यमामयम्। जीर्णे हितं मितं चाद्यात्। न वेगानीरयेद्बलात्। न वेगितोऽन्यः कार्यः स्यात्। न वेगितोऽन्यकार्यः स्यात्। नाजित्वा साध्यमामयम्। सुखार्थाः सर्वभूतानां सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः। मताः सर्वाः प्रवृत्तयः। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः। सुखं च न विना धर्मात्। सुखं च न विना धर्मात्। तस्मात् धर्मपरो भवेत्। तस्मात् धर्मपरो भवेत्। सुखं च न विना धर्मात्। तस्मात् धर्मपरो भवेत्। सुखं च न विना धर्मात्। तस्मात् धर्मपरो भवेत्। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः। सुखं च न विना धर्मात्। तस्मात् धर्मपरो भवेत्। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः। सुखं च न विना धर्मात्। तस्मात् धर्मपरो भवेत्। भक्त्या कल्याणमित्राणि भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः। सेवेतेतरदूरगः। भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः। भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः। हिंसास्तेयान्यथा कामम्। हिंसास्तेयान्यथा कामम्। पैशुन्यं परुषानृते। पैशुन्यं परुषानृते। हिंसास्तेयान्यथा कामम्। पैशुन्यं परुषानृते। हिंसास्तेयान्यथा कामम्। पैशुन्यं परुषानृते। भक्त्या कल्याणमित्राणि सेवेते तद् भक्त्या कल्याणमित्राणि। सेवेतेतरदूरगः। हिंसास्तेयान्यथा कामं पैशुन्यं परुषानृते। भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः। हिंसास्तेयान्यथा कामं पैशुन्यं परुषानृते। सम्भिन्नालापं व्यापादम् सम्भिन्नालापं व्यापादम् अभिद्यां दृग्विपर्ययम्। अभिध्यां दृग्विपर्ययम्। सम्भिन्नालापं व्यापादम् अभिद्यां दृग्विपर्ययम्। सम्भिन्नालापं व्यापादम् अभिध्यां दृग्विपर्ययम्। पापं कर्मेति दशधा। पापं कर्मेति दशधा। कायवाङ्मानसैस्त्यजेत्। कायमां कायवाङ्मानसैस्त्यजेत्। पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत्। पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत्। सम्भिन्नालापं व्यापादम् अभिद्यां दृग्विपर्ययम्। पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत्। सम्भिन्नालापं व्यापादम् अभिध्यां दृग्विपर्ययम्। पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत्। अवृत्तिव्याधिशोकर् अवृत्तिव्याधिशोकार्तान् अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। अनुवर्तेत शक्तितः। अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। अवृत् अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। आत्मवत् सततं पश्येत्। आत्मवत् सततं पश्येत्। अपि कीटपिपीलिकम्। अपि कीटपिपीलिकम्। आत्मवत् सततं पश्येत्। अपि कीटपिपीलिकम्। आत्मवत् सततं पश्येत्। अपि कीटपिपीलिकम्। आवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। आत्मवत् सततम् आवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। आत्मवत् सततं पश्येत्। अपि कीटपिपीलिकम्। अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः। आत्मवत् सततं पश्येत्। अपि कीटपिपीलिकम्। अर्चये देवगोविप्र अर्चयेद्देव गोविप्र वृद्धवैद्यनुपातिथीन्। वृद्धवैद्यनृपातिथीन्। अर्चये देवगोविप्र वृद्धवैद्यनृपातिथीन्। अर्चयेद्देव गोविप्र वृद्धवैद्यनृपातिथीन्। विमुखान्नार्थिनः कुर्यात्। विमुखान्नार्थिनः कुर्यात्। नावमन्येत नाक्षिपेत्। नावमन्येत नाक्षिपेत्। विमुखान्नार्थिनः कुर्यात्। नावमन्येत नाक्षिपेत्। विमुखान्नार्थिनः कुर्यात्। नावमन्येत नाक्षिपेत्। अर्चयेद्देवगोविप्र वृद्धवैद्यनुपातिथीन्। विमुखान्नार्तिनः कुर्यात्। नावमन्येत नाक्षिपेत्। अर्चयेद्देव गोविप्र वृद्धवैद्यनुपातिथीन्। विमुखान्नार्थिनः कुर्यात्। नावमन्येत नाक्षिपेत्। उपकारप्रधानः स्यात्। उपकारप्रधानः स्यात्। अपकारपरेऽप्यरौ। अपकारपरेऽप्यरौ। उपकारप्रधानः स्यात्। अपकारपरेऽप्यरौ। उपकारप्रधानः स्यात्। अपकारपरेऽप्यरौ। सम्पद्विपत्स्वेकमनाः। सम्पद्विपत्स्वेकमनाः। हेतावीर्ष्येत्फलेन तु। हेतावीर्ष्येत्फलेन तु। सम्पद्विपत्स्वेकमनाः। हेतावीर्ष्येत्फलेन तु। सम्पद्विपत्स्वेकमनाः हेतावीर्ष्येत्फलेन तु। उपकारप्रधानः स्यात्। अपकारपरेऽप्यरौ। सम्पद्विपत्स्वेकमनाः। हेतावीर्ष्येत्फलेन तु। उपकारप्रधानः स्यात्। अपकारपरेऽप्यरौ। सम्पद्विपत्स्वेकमनाः हेतवीर्ष्येत्फलेन तु हेतावीर्ष्येत्फलेन तु। काले हितं मितं ब्रूयात्। काले हितं मितं ब्रूयात्। अविसंवादि पेशलम्। अविसंवादिपेशलम्। काले हितं मितं ब्रूयात्। अविसंवादि पेशलम्। काले हितं मितं ब्रूयात्। अविसंवादिपेशलम्। पूर्वाभिभाषी सुमुखः। पूर्वाभिभाषी सुमुखः। सुशीलः करुणामृदुः। सुशीलः करुणामृदुः। पूर्वाभिभाषी सुमुखः। सुशीलः करुणामृदुः। पूर्वाभिभाषी सुमुखः। सुशीलः करुणामृदुः। काले हितं मितं ब्रूयात्। अविंस् काले हितं मितं ब्रूयात्। अविसंवादिपेशलम्। पूर्वाभिभाषी सुमुखः। सुशीलः करुणामृदुः। काले हितं मितं ब्रूयात्। अविसंवादिपेशलम्। पूर्वाभिभाषी सुमुखः। सुशीलः करुणामृदुः। नैकः सुखी न सर्वत्र। नैकः सुखी न सर्वत्र। विश्रब्धो न च शङ्कितः। विश्रब्धो न च शङ्कितः। नैकः सुखी न सर्वत्र। विश्रब्धो न च शङ्कितः। नैकः सुखी न सर्वत्र। विश्रब्धो न च शङ्कितः। न कञ्चिदात्मनः शत्रुम्। न कञ्चिदात्मनः शत्रुम्। नात्मानं कस्यचिद्रिपुम्। नात्मानं कस्यचिद्रिपुम्। न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुम्। न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुम्। न कञ्चिदात्मनः शत्रुम्। नात्मानं कस्यचिद्रिपुम्। नैकः सुखी न सर्वत्र। विश्रब्धो न च शङ्कितः। न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुम्। नैकः सुखी न सर्वत्र। विश्रब्धो न च शङ्कितः। न कञ्चिदात्मनः शत्रुम्। नात्मानं कस्यचिद्रिपुम्। प्रकाशयेन्नापमानं। प्रकाशयेन्नापमानम्। न च निःस्नेहितां प्रभोः। न न च निःस्नेहतां प्रभोः। न च निःस्नेहतां प्रभोः। न च निःस्नेहतां प्रभोः। प्रकाशयेन्नापमानं। न च निःस्नेहतां प्रभोः। प्रकाशयेन्नापमानम्। न च निःस्नेहतां प्रभोः। जनस्याशयमालक्ष्य। जनस्याशयमालक्ष्य। यो यथा परितुष्यति। यो यथा परितुष्यति। जनस्याशयमालक्ष्य। यो यथा परितुष्यति। जनस्य जनस्याशयमालक्ष्य। यो यथा परितुष्यति। प्रकाशयेन्नापमानं। न च निःस्नेहतां प्रभोः। जनस्याशयमालक्ष्य। यो यथा परितुष्यति। प्रकाशयेन्नापमानं। न च निःस्नेहतां प्रभोः। जनस्याशयमालक्ष्य। यो यथा परितुष्यति। तं तथैवानुवर्तेत। तं तथैवानुवर्तेत। पराराधप पराराधनपण्डितः। पराराधनपण्डितः। तं तथैवानुवर्तेत। पराराधनपण्डितः। तं तथैवानुवर्तेत। पराराधनपण्डितः। न पीडयेदिन्द्रियाणि। न पीडयेदिन्द्रियाणि। न चैतान्यतिलालयेत्। न चैतान्यतिलालयेत्। न पीडयेदिन्द्रियाणि। न चैतान्यतिलालयेत्। न पीडयेदिन्द्रियाणि। न चैतान्यतिलालयेत्। तं तथैवानुवर्तेत। पराराधनपण्डितः। न पीडयेदिन्द्रियाणि। न चैतान्यतिलालयेत्। तं तथैवानुवर्तेत। पराराधनपण्डितः। न पीडयेदिन्द्रियाणि। न चैतान्यतिलालयेत्। त्रिवर्गशून्यं नारम्भम्। त्रिवर्गशून्यं नारम्भम्। भजेत्तं चाविरोधयन्। भजेत्तं चाविरोधयन्। त्रिवर्गशून्यं नारम्भम्। भजेत्तं चाविरोधयन्। त्रिवर्गशून्यं नारम्भम्। भजेत्तं चाविरोधयन्। अनुयायात् प्रतिपदम्। अनुयायात् प्रतिपदम्। सर्वधर्मेषु मध्यमाम्। सर्वधर्मेषु मध्यमाम्। अनुयायात् प्रतिपदम्। सर्वधर्मेषु मध्यमाम्। अनुयायात् प्रतिपदम्। सर्वधर्मेषु मध्यमाम्। त्रिवर्गशून्यं नारम्भम्। भजेत्तं चाविरोधयन्। अनुयायात् प्रतिपदम्। सर्वधर्मेषु मध्यमाम्। त्रिवर्गशून्यं नारम्भम्। भजेत्तं चाविरोधयन्। अनुयायात् प्रतिपदम्। सर्वधर्मेषु मध्यमाम्।